ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्वहतीयप्रकरणम् अथवा ठगधिकारप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र दशमः पाठः गतपाठः प्रवृत्तः। तत्र सर्वादौ अस्माभिः कार्मस्ताच्छील्ये इति सूत्रं पठितं षष्ठाध्यायस्थं। तत्र ताच्छील्यार्थे कर्मशीलं अस्य इत्यस्मिन् अर्थे तत्र कर्मन् इति शब्दात् तत्र छत्रादिभ्यो णः इत्यनेन सूत्रेण णप्रत्यये परतः सति तत्र कार्मस्ताच्छील्ये इत्यनेन सूत्रेण टिलोपः निपात्यते। तत्र कार्मः इति रूपं सिद्धं भवति। कर्मशीलः कार्मः इति तत्र नस्तद्धिते इत्यनेन एव टिलोपे सिद्धे पुनः टिलोप विधानम् अत्र कुतः इति चेत् अणकार्यं ताच्छीलिकेणेपि भवति इति। यद्यपि तत्र अन् इति प्रकृतिभावः यः वर्तते सः प्रकृतिभावः अणप्रत्यये परतः न भवति, अणप्रत्यये परतः एव भवति। तर्हि अत्र टिलोपनिपातनार्थस्य किं प्रयोजनं? यदा टिलोपस्य यदा बाधः एव अन् इत्यनेन न भवति अणप्रत्यये परगत्वाभावे, तर्हि निपातनेनापि किम् इति तत्र कार्मस्ताच्छील्ये इति निपातनं व्यर्थं स्यात् इति चेत् व्यर्थं सदिदं निपातनं टिलोपनिपातनम् अत्र ज्ञापयति यत् तत्र ताच्छीलिकेणेपि परतः अणकार्यं तु भवत्येव। अतः कार्मः इति रूपं तत्र सिद्धं भवति। न कार्मः इति तु सिद्धं भवत्येव, परन्तु चौरी नाम चुराशीलम् अस्य इत्यस्मिन् अर्थे चौरः इति रूपं भवति, परन्तु तत्र अणान्तादपि तत्र टिड्ढाणयन्द्वयस्य इत्यनेन प्रत्यये सति चौरी इति रूपं सिद्धं भवति। एवमेव तापसी इत्यपि च तत्र सिद्ध्यति ङीपा इत्यादि सिद्ध्यति इत्युक्तम्। तर्हि तत्र प्रत्युदाहरणं दृष्टं यत् ताच्छील्यार्थः यदि न भवति तर्हि तु तत्र टिलोपः न भवति इति। अन् इत्यनेन प्रकृतिभावः तत्र भवत्येव इति तत्र अस्माभिः पठितं। तत्र कार्मणः इति रूपं कर्मणः इदं कार्मणः इति रूपं कर्मणः अयं कार्मणः इति रूपं च तत्र अस्माभिः साधितं। ततः परं तत्र अस्माभिः सूत्रान्तरं पठितं कर्माध्ययने वृत्तम् इति। तत्र प्रथमान्तात् षष्ठ्यर्थे ठक् स्यात् अध्ययने वृत्ता या क्रिया सा चेत् प्रथमान्तस्य अर्थः इति सूत्रस्य अर्थः दृष्टः। एकम् अन्यत् वृत्तम् अस्य इति ऐकान्निकः इति उदाहरणं तत्र साधितं। यस्याध्ययने प्रवृत्तस्य परीक्षाकाले विपरीतोच्चारणं स्खलितम् एकं जातं सः ऐकान्निकः भवति इति तस्य तत्र रूपसिद्धिः अस्माभिः कृता। ततः तत्र अग्रिमं सूत्रं हितं भक्षाः इति अस्माभिः पठितं। नैव ततः पूर्वं बफजपूर्वदा ठच इति नाम प्राक्तनसूत्रेण यदुक्तं तदेव एतेनापि उच्यते। यदि पूर्वपदं बह्वच तत्र स्यात् तर्हि तत्र अस्माभिः उदाहरणं दृष्टं। द्वादशान्निकः एवं खलु, द्वादश अन्यानि कर्माणि अध्ययने वृत्तानि अस्य इति द्वादशान्निकः इति। तत्र 12 अपपाठः अस्य जातः इति अर्थः उदाहरणस्य अस्माभिः ज्ञातः। हितं भक्षाः इति अग्रिमं सूत्रं पठितं। तत्र तदस्मै हितं इत्यस्मिन् अर्थे तत्र प्रथमान्तात्
ठक् प्रत्ययः भवति। प्रथमान्तार्थः भक्षाश्चेत् इति तस्य अर्थः दृष्टः। उदाहरणम् अपूपभक्षणं हितम् अस्मै आपूपिकः इति तत्र दृष्टं। ततश्च तदस्मै दीयते नियतम् इति अग्रिमं सूत्रं पठितं। नाम नियतं तत् अस्मै दीयते इत्यस्मिन् अर्थे ठक् औत्सर्गिकः प्रत्ययः भवति। अग्रभोजनं नियतं दीयते अस्मै इति आग्रभोजनिकः इति उदाहरणं तत्र अस्माभिः साधितम्। एवञ्च शाणामांसौदनात् टिठन् इति तत्र अग्रिमं सूत्रं पठितं। तस्य अर्थः दृष्टः। यद् तत्र शाण मांसौदनात् इति शब्दात् अपि च मांसशब्दात् ओदनशब्दात् च तदस्मै दीयते नियतमित्यस्मिन् अर्थे औत्सर्गिकः ठक् प्रत्ययः भवति। शाणिकः शाणिकी इति उदाहरणम्। अपि च मांसौदनिकः मांसौदिनिकी, मांसिकः मांसिकी, ओदनिकः ओदनिकी इत्यादीनि च अन्यानि उदाहरणानि तत्र सिद्ध्यन्ति इति अस्माभिः तत्र ज्ञातम्। अत्र ठका एव सिद्धे, नाम शाणिकः शाणिकी, मांसौदनिकः मांसिकी, मांसौदिनिकी, मांसिकः मांसिकी इत्यादीनि इमानि उदाहरणानि ठका एव खलु साधयितुं शक्यन्ते। तदस्मै दीयते नियतम् इत्यनेन एव। तर्हि कुतः टिठन् आरब्धः इति चेत् ओदने इति शब्दादपि टिठनि सति तत्र आदिवृद्धिरहितं रूपम् औदनिकः इति स्यात्। क्षन्तव्यः, ओदनिकः इति स्यात्। तदर्थम् अयं टिठन् आरब्धः। तेनैव च ज्ञायते यत् पृथक् पृथक् मांस ओदन इति आभ्यां शब्दाभ्याम् अत्र तत्र प्रत्ययः भवति, ठक् प्रत्ययः, टिठन् प्रत्ययः भवति इत्यर्थः। अपि च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। ठकैव सिद्धे ओदनिक इति आदिवृद्ध्यभावार्थं प्रत्ययान्तर्विधानमिति भावः। समीचीनम्। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च प्राग्वहतीयप्रकरणस्यास्य अथवा ठगधिकारप्रकरणस्यास्य 10मः पाठः प्रावर्तिष्ट। अधुना तावत् अस्य ठगधिकारप्रकरणस्य अथवा प्राग्वहतीयप्रकरणस्यास्य तत्र 11 पाठः अस्माकं क्रमे तत्र भवति आरब्धः। समीचीनं। तत्र 11 अस्मिन् पाठे अस्माभिः अग्रिमं सूत्रं पठनीयं वर्तते। तच्च वर्तते एवं। कथं भक्तादणन्यतरस्याम् इति सूत्रस्य पदच्छेदः तु द्रष्टव्यः। भक्तात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। अण इति द्वितीयं पदं भवति प्रथमाविभक्तेः एकवचनान्तम्। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति विभाषार्थे, विकल्पार्थे। प्रकृते तत्र व्याख्याता कथयति, पश्यन्तु। तदस्मै दीयते नियतम् इत्येव, नाम तदस्मै दीयते नियतम् इत्यस्य अनुवर्तनं भवति इति। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एतेषां च पदानाम् अत्र अनुवर्तनं भवति। एतेषां सूत्राणाम् अत्र सूत्रे अनुवर्तनं भवति। सम्यक्। ततः अत्र सूत्रार्थः अस्माभिः ज्ञेयः। मूले उक्तं पक्षे ठक्, नाम पक्षे ठक् प्रत्ययः भवति इति। तर्हि सूत्रार्थः कः? भक्त इति शब्दात् अन्नार्थे भक्त इति शब्दः प्रयुज्यते।
विभिन्नार्थे अपि उपयुज्यते। भक्ति इत्यस्मात् शब्दात् तदस्मै दीयते नियतम् इत्यस्मिन् अर्थे तत्र विकल्पेन अण इति प्रत्ययः भवति, पक्षे ठक् प्रत्ययः भवति। तर्हि तदस्मै दीयते नियतम् इति अर्थश्रवणेन ज्ञायते यत् तत्र भक्त इति शब्दः अन्नपर्यायः एव, तेन अन्नमेव अत्र ग्राह्यं। सम्यक्। अग्रे तत्र उदाहरणं पश्यामः। मूले भक्तम् अस्मै दीयते नियतं भाक्तः, भक्तं नाम अन्नं, नपुंसकलिङ्गे भवति। भाक्तः तर्हि भक्तशब्दात् अणि सति भाक्तः इति रूपं भवति, आदिवृद्धौ अलोपे च सति। ठकि तु भाक्तिकः, भक्तशब्दात् ठक् भाक्तिकः इति रूपं तत्र सिद्धं भवति। सम्यक्। एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं भवति तत्र नियुक्तः इति। तत्र इति अव्ययपदं भवति, सप्तमी द्योतकं। नियुक्तः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। अत्र औत्सर्गिकः ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येते च सर्वेपि अनुवर्तन्ते। सूत्रार्थः अत्र कर्तव्यः। व्याख्याता कथयति, पश्यन्तु। अस्मिन्नर्थे सप्तम्यन्तात् ठक् स्यादित्यर्थः। नाम अस्मिन्नर्थे सप्तम्यन्तात् ठक् प्रत्ययो भवति। कस्मिन्नर्थे? तत्र नियुक्ते। सप्तम्यर्थः कुतः लभ्यते? समर्थानां प्रथमाद्वा इत्यनेन तत्र इत्यस्य ग्रहणात्। यतः तत्र इत्यस्य अर्थः नाम तद् सप्तम्यन्तम् इत्येव, यतः सप्तम्यर्थे त्रल् प्रत्ययः विधीयते इति कृत्वा। सम्यक्। अग्रे कथयति नियुक्तः अर्थात् अधिकृतः। एवं खलु, नियुक्तो नाम अधिकृतः इत्यर्थः। तत्र उच्यते संरक्षणादौ प्रेरित इति यावत्, इतोपि सरलार्थं कृत्वा नियुक्तशब्दस्य कथयन्नस्ति। नाम संरक्षणादौ सम्प्रेरितः प्रेरितः यः सः अत्र उच्यते इत्यर्थः। अग्रे उदाह्रियते आकरिकः। मूले तावत् एवम् आकरिकः इति उदाहरणं दत्तं वा? सत्यम्, इदमेव दत्तम्। आकरे नियुक्तः आकरिकः इति। वा? अतः तत्र आकर इति शब्दात् प्रकृते ठक् प्रत्ययः भवति। एवं खलु। ठकि सति पर्जन्यवलक्षणप्रवृत्ति आदिवृद्धिः अलोपः इकादेशस्तु भवत्येव। आकार इक आकरिक सुप्रत्ययः सस्य ऋत्वे विसर्गति आकरिक इति रूपं सिद्धं भवति। आकर शब्दस्य अर्थं कथयन्नस्ति व्याख्याता, पश्यन्तु। आकरो रत्नाद्युद्भवस्थानम् इति। एवं खलु। नाम रत्नादीनाम् उद्भवस्थानं यद् भवति तत् स्थानम् आकरः इत्युच्यते। सम्यक्। एवं खलु। नाम भूमौ तद् बृहत् तादृशस्थानं भवति, उद्योगक्षेत्रमिव, यतः रत्नानां तत्र लाभः अर्थात् सम्प्राप्तिः भवति इति। तत् स्थानम् आकरः इत्युच्यते। आदिशब्देन तत्र अन्येषां पदार्थानामपि तत्र प्राप्तिस्थानम् आकर इति वक्तुं शक्यते। समीचीनम्। इति एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं पश्यामः। तच्च एवं वर्तते अगारान्ताठन्। अगारान्तात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। ठन् इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। अगारः अन्ते यस्य तद् अगारान्तं, तस्मात् अगारान्तात् एवं रीत्या तत्र पञ्चम्यन्ततया अत्र नाम बहुव्रीहि समासद्वारा विग्रहः ज्ञातव्यः, तथा पञ्चमी विभक्त्यन्तमिदम् इति ज्ञेयम्। प्रकृते व्याख्यातारं पश्यन्तु। तत्र नियुक्त इत्येव, नाम तत्र नियुक्तः इति अनुवर्तते इति। तत्र सूत्रार्थः कर्तव्यः। इति
तादृशः शब्दः यः अगारान्तः वर्तते तस्मात् सप्तम्यन्तात् तत्र नियुक्तः इत्यस्मिन् अर्थे ठन् इति प्रत्ययः भवति इत्यर्थः। व्याख्याता कथयति नित्वान्नादिवृद्धिः, नाम ठन् इति नित् वर्तते, अतः आदिवृद्धिर्न भवति, नाम निमित्तन् आदिवृद्धिः निमित्तं न भवति, तस्य नित्करणम् इत्यर्थः। तदाह देवागारिक इति मूले पश्यन्तु। देवागारे नियुक्तः देवागारिकः, तर्हि देवागार इति देवस्य आगारः देवागारः, आगारो नाम तदेव मन्दिरम् अथवा प्रकोष्ठविशेषः, स्थानविशेषः वा, तस्मिन् नियुक्तः इत्यस्मिन् अर्थे देवागार इति शब्दात् ठन् प्रत्ययः भवति, तस्य इकादेशः देवागार इक, रेफोत्तरवर्तिनः अकारस्य लोपः भवति, देवागारु इक देवागारिक, सुप्रत्ययः सस्य रुक्ते विसर्गे सति देवागारिकः इति रूपं तत्र भवति सिद्धम्। सम्यक्। ततः तत्र अग्रिमं सूत्रम् इदानीं पठ्यते। गतसूत्रे एतावानेव विशेषः। अग्रिमं सूत्रं भवति अध्यायिन्यदेशकालात् इति। तत्र सूत्रे अध्यायिनि इति अध्यायिन् इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं रूपं पदं भवति प्रथमं। द्वितीयं पदं भवति अदेशकालात् इति। अदेशकालात् इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं रूपं भवति। समीचीनम्। देशश्च कालश्च देशकालौ, नैव, देशश्च कालश्च देशकालं, न देशकालम् अदेशकालं, तस्मात् अदेशकालात्, एवं रीत्या अत्र विग्रहः कर्तव्यः। ततः अत्र तत्र नियुक्तः इति सूत्रम् अनुवर्तते। समीचीनम्। औत्सर्गिकः ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येतच्च सर्वमत्र अनुवर्तते। सम्यक्। व्याख्याता कथयति निषिद्धेति। मूले पश्यन्तु। निषिद्धदेशकालवाचकात् ठक् स्यात् अध्येतरि। नाम निषिद्धदेशकालवाचकात्, नाम निषिद्धः देशः कश्चन भवति खलु, यत्र गमनं प्रतिगमनं वा निषिद्धं भवति, एवं खलु। अपि च निषिद्धकालः भवति, एवं खलु। नाम अस्मिन् काले इदं कार्यं न कर्तव्यम्, अस्मिन् काले तत्र अध्यापकः यः वर्तते तस्मिन् अध्यापकः वा अथवा अस्मिन् काले राजा भिन्नं स्वकीयं कार्यं करोति, अतः अस्मिन् काले स्वकीयं कार्यं परित्यज्य राज्ञः सविधे गन्तव्यम्, अतः अयं कालः तदर्थं निषिद्धकालः वर्तते, अतः अस्मिन् काले नाध्येतव्यम् इति। नाम यः कोऽपि कालः तत्र निषेधितः भवति, नाम यस्य निषेधः तत्र कृतः भवति, सः कालः निषिद्धकालः इत्युच्यते। नाम निषेधः कुतः गम्यते, तत्र नया गम्यते, नै अस्ति खलु, अदेशकालात् इति। अत एव निषिद्धदेशकालात् निषेधवाचकः अत्र नै वर्तते। अत एव निषिद्धदेशकालात्, निषिद्धदेशकालवाचकात् नाम निषिद्धदेशवाचकः यः शब्दः अथवा निषिद्धकालवाचकः यः शब्दः, तस्मात् ठक् स्यात् अध्येति, नाम ठक् प्रत्ययो भवति अध्येतुः अर्थे गम्यमाने, अध्येत्रर्थे गम्यमाने इत्यर्थः। सम्यक्। यथा तत्र अग्रे उच्यते श्मशाने अधीते श्माशानिकः इति। तर्हि अत्र नाम अत्र गतसूत्रात् नियुक्त इति न अनुवर्तते। मया पूर्वं नियुक्त इति उक्तं खलु, तन्न, केवलं तत्र इति पदमेव अनुवर्तते, अतः तत्र अवधानं कुर्वन्तु। समीचीनं। तर्हि तत्र व्याख्यात्रा
अपि उक्तं। पश्यन्तु, अदेशकाल इत्यत्र, नाम अदेशकाल इति पदे नै निषिद्धे वर्तते इति भावः, नाम निषेधार्थे अयं नै वर्तते। अतः गतसूत्रात् तत्र तत्र इत्येव लभ्यते, नियुक्तः इति न लभ्यते। सम्यक्। तर्हि श्माशानिकः इति तत्र उदाह्रियते। कथं तस्य विग्रहः इति चेत्, श्मशाने अधीते श्माशानिकः इति। श्मशाने अध्ययनं निषिध्यते। कुतः? तत्र श्मशानवातावरणं किञ्चित् भिन्नं भवति। शवानां दर्शनेन अथवा तत्र विलापादीनां च दर्शनेन तत्र नाम भिन्नम् एव वातावरणं भवति। बुद्धेः विचाराः तत्र किञ्चित् अशान्ताः स्युः, तामसत्वञ्च प्राप्नुयुः इति कृत्वा श्मशाने नाध्येतव्यम्, एकाग्रताभङ्गः भवति इति निषेधः उच्यते। एवं खलु? तर्हि निषिद्धस्थाने श्मशाने यः अधीते सः श्माशानिकः भवति। तर्हि श्मशान इति शब्दात् तत्र ठक् भवति, इकादेशः, आदिवृद्धिः, मकारोत्तरवर्तिनः अकारस्य आ इति आदेशः भवति। श्माशानिका, श्माशान इका अलोपः, श्माशान इका, श्माशानिक इति, श्माशानिका इति शब्दः तत्र सिद्धः भवति। अतः सुप्रत्यये सति श्माशानिकः इति रूपं सिद्धं भवति। सम्यक्। ततः चातुर्दशिकः, मूले उक्तं चतुर्दश्याम् अधीते चातुर्दशिकः इति। तत्र चतुर्दशी तिथिः या वर्तते तत्र नाध्येतव्यं, तस्यां नाध्येतव्यम् इति कथयन्ति। तत्रापि प्रयोजनं भवति। यथा इदानीं पक्षं यावत् अस्माभिः अधीतं, तर्हि चतुर्दशी या वर्तते तस्याम् अध्ययनं न कर्तव्यं, परन्तु यद् अधीतम् एतावता अस्माभिः समग्रेऽपि पक्षे तस्याः चिन्तनं कर्तव्यम्। अथवा आचार्यस्य पुरतः आगत्य तत्र प्रतिपादनीयं, विनूतनतया तु किमपि नाध्येतव्यम् इति। एवं चतुर्दशी एका एव न, अन्यापि तिथयः यदि तत्र तत्तद् गुरुकुलनियमवशात् अथवा तत्तद् परिवेशवशात् तत्तद् स्थानविशेषनियमवशात् प्रतिषिद्धाः भवन्ति, तर्हि तस्मिन् परिवेशे तस्मिन् देशे तानि दिनानि निषिद्धानि भवितुम् अर्हन्ति। एवं खलु? अध्येत्रे सम्यक्। तर्हि निषिद्धायां चतुर्दश्याम् अधीते, निषिद्धकालयुक्ता चतुर्दशी इति भवति। एवं खलु? तर्हि चतुर्दशी इत्यस्मात् शब्दात् अधीते इत्यस्मिन् अर्थे तद् सप्तम्यन्तात् अध्यायन्यदेशकालात् इत्यनेन सूत्रेण औत्सर्गिकः ठक् भवति। चतुर्दशी ठक्, इकादेशः, चतुर्दशी इक आदिवृद्धिः, चातुर्दशी इक ईलोपः यस्य चेतेन चातुर्दश इक चातुर्दशिका, सुप्रत्ययः सस्य विसर्गे सति चातुर्दशिकः इति रूपं तत्र भवति सिद्धम्। व्याख्याता कथयति, देशकालभिन्नादिति व्याख्याने तु इह न स्यादिति भावः इति। नाम व्याख्यानं कथं कृतं मूले इति चेत् निषिद्धदेशकालवाचकात्, एवं खलु? यदि देशकालभिन्नात् इति उच्येत वा न वा, तर्हि तु इह नाम ठक् न स्यात् इति भावः। देशकाल वाचकात्, निषिद्धदेशकालवाचकात् इति एकः तत्र निषेधः कृतः वर्तते। देशकालभिन्नात् इति एकः भिन्नः अर्थः नयः वर्तते। एवं खलु? नाम अत्र भिन्नार्थः यदि स्यात् तर्हि तु एताभ्यां शब्दाभ्यां श्मशान चतुर्दशी इति एताभ्याम् अत्र ठक् न स्यात्। अपि तु देशकालवाचकः नास्ति यः शब्दः, एवं तदेव देशवाचकः नास्ति यः शब्दः, कालवाचकश्च नास्ति यः शब्दः,
तादृशादेव शब्दात् तत्र ठक् प्रत्ययः स्यात्, परन्तु यदा नयः निषिद्धार्थः स्वीकृतः तदा अयमर्थः आगतः। कः? निषिद्धदेशकालवाचकात् ठक् स्यात् अध्येतरी इति। सम्यक्। इति अयं विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं वर्तते एवम्: कठिनान्तप्रस्तारसंस्थानेषु व्यवहरति। तत्र कठिनान्तप्रस्तारसंस्थानेषु इति एकं पदं सप्तम्यन्तं सप्तमीविभक्तेः बहुवचनान्तं भवति। व्यवहरति। व्यवहरति इति वि अव इति उपसर्गद्वयपूर्वकात् हरधातु हरणे इति धातोः लिटि क्षन्तव्यः लटि प्रथमपुरुषस्य एकवचने इदं क्रियापदं भवति। तत्र मूले एव कथयन्नस्ति, पश्यन्तु। तत्र इत्येव, अर्थात् तत्र नियुक्तः इत्यस्मात् तत्र इत्यनुवर्तते इति अनुवर्तते। परन्तु ततः पूर्वम् अत्र कठिनान्तप्रस्तारसंस्थानेषु इत्यस्य विग्रहः कर्तव्यः। कठिनान्तश्च प्रस्तारश्च संस्थानञ्च। कठिनान्तप्रस्तारसंस्थानानि तेषु कठिनान्तप्रस्तारसंस्थानेषु सप्तमीविभक्ते बहुवचनान्तम् इत्युक्तमेव। कठिनान्त इत्यत्र समस्तपदेपि प्रथमं पदं यद् वर्तते तत्रापि समासो वर्तते। कठिन अन्ते अस्ति यस्य तत् कठिनान्तम्। कठिन इति शब्दः इत्यर्थः। सः अन्ते अस्ति यस्य सः तत् कठिनान्तम्। सम्यक्। तत्र नियुक्तः इत्यस्मात् तत्र इत्यनुवर्तते इत्युक्तमेव। औत्सर्गिकः ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते च अत्र अनुवर्तन्ते। सम्यक्। व्याख्याता सूत्रार्थं करोति अस्मिन्नर्थे। नाम तत्र व्यवहरति, तत्र क्व कठिनान्तप्रस्तारसंस्थानेषु व्यवहरति इत्यस्मिन्नर्थे कठिनान्तप्रस्तारसंस्थान एभ्यः सप्तम्यन्त्येभ्यः ठक् इत्यर्थः। नाम एतेभ्यः ठक् इति प्रत्ययो भवति इत्यर्थः। सम्यक्। उदाह्रियते। वंशकठिनशब्दं विवृणोति, एवं किल? वंशाः इति मूले पश्यन्तु। वंशकठिने व्यवहरति वांशकठिनिकः, एवं खलु? तत्र कथयति वंशाः वेणवः। वंशः अर्थात् वेणवः, काष्ठविशेषो भवति खलु, अथवा वृक्षविशेषः। कठिनाः यस्मिन् देशे सः वंशकठिनः, एवं खलु? कथयति व्यवहरणम् उचितक्रिया तदाह यस्मिन् देशे, एवं खलु? नाम कठिनाः नाम दुर्लभः, तथा एवं किल? नैव, दुर्लभः इति न, कठोराः। कठिनः अर्थात् कठोराः सुदृढाः भवन्ति यस्मिन् देशे। सः देशः कः भवति? वंशकठिनः देशः भवति। तत्र उदाह्रियते वंशकठिने व्यवहरति। आदौ उदाहरणम् उक्तवान्, ततः वंशकठिनशब्दस्य अर्थम् उक्तवान् मूले। वंशकठिने व्यवहरति, वंशकठिनः इति देशविशेषः। वंशकठिने व्यवहरति वांशकठिनिकः। तत्र वंशकठिन इति शब्दात् ठकप्रत्ययः भवति, औत्सर्गिकः। अत्र तस्य इकादेशः आदिवृद्धिः। वांशकठिन इक, वांशकठिनिका सुप्रत्ययः सस्य ऋत्वविसर्गे सति वांशकठिनिकः इति रूपं तत्र भवति सिद्धम्। सम्यक्। अग्रे कथयति नाम उदाहरणस्य अर्थं कथयन् अस्ति मूले। पश्यन्तु पुनः किम्। वंशकठिने
न तस्मिन् देशे या क्रियाः यथा अनुष्ठेयाः तां तथैव अनुतिष्ठति इत्यर्थः। नाम वंशकठिने व्यवहरति इत्यस्य को अर्थः? नाम वंशकठिनाख्यः यः देशः तस्मिन् देशे या क्रिया यथा यथा अनुष्ठेया तां क्रियां तथैव अनुतिष्ठति, नाम तां क्रियां तथैव सम्पादयति इत्यर्थः अस्य उदाहरणस्य। सम्यक्। व्याख्याता अग्रे कथयति प्रस्तारसंस्थानशब्दौ अवयवसन्निवेशपर्यायौ इति। अवयवसन्निवेशपर्यायौ एतौ शब्दौ स्तः कौ? प्रस्तारशब्दः अपि च संस्थानशब्दः। प्रस्तारः नाम अल्पस्समूहः इति, संस्थानं नाम समूह इत्यस्मिन् अर्थे अपि व्यवह्रियते। अवयवसन्निवेशपर्यायौ नाम अवयवानां सन्निवेशः क्व भवति? समूहे खलु भवति। तादृश अर्थपर्यायौ अवयवसन्निवेशपर्यायौ एतौ प्रस्तारसंस्थानशब्दौ वर्तेते इत्यर्थः। सम्यक्। तत्र उदाहरणमस्ति खलु मूले, पश्यन्तु। प्रास्तारिकः, सांस्थानिकः। प्रस्तारे व्यवहरति इत्यस्मिन् विग्रहे तत्र प्रस्तार इति सप्तम्यन्तात् ठकि सति इकादेशे आदिवृद्धौ अलोपे च सति प्रास्तारिकः इति रूपं सिद्धं भवति। ततः सांस्थानिकः, संस्थाने व्यवहरति इत्यस्मिन् अर्थे संस्थान इति शब्दात् ठकि सति इकादेशः आदिवृद्धिः अलोपः सांस्थानिक सांस्थानिक सुप्रत्ययः सस्य रुक्तविसर्गे सति सांस्थानिकः इति रूपं तत्र भवति सिद्धं। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। ततः अग्रे कथयति निकटे वसति। अग्रिमं सूत्रं निकटे इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनं भवति। निकटे इति शब्दात् वसति। वसति इति वस इति धातोः लट्लकारे प्रथमपुरुषे एकवचने इदं क्रियापदं भवति। तत्र कथयति अस्मिन् अर्थे नाम निकटे वसति इत्यस्मिन् अर्थे अत्र तदेव औत्सर्गिकः ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येते च अनुवर्तन्ते। सम्यक्। अस्मिन् अर्थे व्याख्यातारं पश्यामः। अस्मिन् अर्थे सप्तम्यन्तान् निकटशब्दात् ठक् इत्यर्थः। निकट इत्यस्मादेव ठक् प्रत्ययः भविष्यति। उदाह्रियते नैकटिको भिक्षुरिति मूले पश्यन्तु। निकटे वसति इति कृत्वा नैकटिकः एषः निकटशब्दात् ठक् इकादेशः आदिवृद्धिः अलोपः नैकट् इक नैकटिक सुप्रत्ययः सस्य रुक्तविसर्गे सति नैकटिकः भिक्षुः इति रूपं तत्र सिद्धं भवति। अग्रे कथयति ग्रामात् क्रोशे भिक्षुणा वस्तव्यम्। एवं खलु, नाम ग्रामात् क्रोशात् दूरे एव भिक्षुः गत्वा वासं कुर्यात् इति शास्त्रमुल्लङ्घ्य, नाम एतादृशं शास्त्रमुल्लङ्घ्य निकटे यो भिक्षुः वसति, एवं खलु, सः वसति तत्रैव अयं ठक् इति भावः। नाम तादृश अर्थे एव अयं ठक् भवति इति अर्थः भावः च अत्र वर्तते इति एतावान् नैव अग्रे कथयति। अत्र व्याख्यानमेव शरणं, नाम एतादृश अर्थस्वीकारे व्याख्यानमेव तत्र शरणं भवति। व्याख्यानं च तदेव धर्मशास्त्रादीनां यथा आज्ञा अनुज्ञा भवति तदनुगुणमेव अत्र व्याख्यानमपि कर्तव्यं भवति इति भावः। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अस्य प्राग्वहतीयप्रकरणस्य अन्तिमं सूत्रं पठामः। तच्च एवम् आवसथात् ष्ठल् इति।
तत्र सूत्रे द्वे पदे स्तः आवसथात् इत्येकं, ष्ठल् इति द्वितीयं। आवसथात् इति पञ्चमी विभक्तेः एकवचनं भवति, ष्ठल् इति प्रथमाविभक्तेः एकवचनं भवति। व्याख्यातारं पश्यन्तु किं कथयति। तत्र वसति इत्यर्थे नाम अनयोः अनुवर्तनं भवति। तत्र नियुक्तः इत्यस्मात् तत्र, निकटे वसति इत्यस्मात् निकटे, क्षन्तव्यः, वसति इति च अनुवर्तते। सम्यक्। तत्र प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते अन्येपि अधिकाराः अत्र लभ्यन्ते। ततः सूत्रार्थः व्याख्यात्रा उच्यमानः वर्तते। पश्यन्तु, तत्र वसति इत्यर्थे आवसथात् सप्तम्यन्तात् ष्ठल् इत्यर्थः। नाम आवसथ इति शब्दात्, परन्तु कीदृशात्, सप्तम्यन्तात् ष्ठल् इति प्रत्ययो भवति इत्यर्थः। सम्यक्। तत्र आवसथ शब्दस्य अर्थं कथयति अग्रे। आवसथं गृहं, नाम आवसथं गृहं भवति इत्यर्थः। तत्र मूले उदाह्रियते आवसथे वसति, आवसथि कः, नाम गृहे वसति इत्यर्थः। एवं खलु। आवसथे यः वसति सः आवसथिकः भवति। आवसथक्, आवसथ शब्दात् ठक् नैव, ष्ठल्, ष्ठलः ठः अवशिष्यते। ठस्य इकादेशः, आदिवृद्धिप्रसङ्गस्तु अत्र नास्ति एव। अतः आवसथ् इक, आवसथिक सुप्रत्ययः सस्य रुत्वविसर्गे सति आवसथिकः इति रूपं तत्र भवति सिद्धं। समीचीनं। तत्र कथयति षित्वं ङीषर्थम् इति। नाम अत्र षित्वं ङीषर्थं भवति इति। ङीष स्त्रियां ङीष् प्रत्ययस्य विधानार्थं भवति इति। तदाह आवसथिकीति मूले पश्यन्तु। षित्वात् ङीष् आवसथिकी, आवसथिका इति शब्दः खलु सिद्धः भवति। ततः षिद्गौरादिभ्यश्च इत्यनेन ङीष् भवति। आवसथिका इ, आवसथिकी सुप्रत्ययः हल्ङ्यादिनसोर्लोपे सति आवसथिकी इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रे अत्र श्लोकवार्तिकं वर्तते। तद्धि एवम् आकर्षात् परपादेः भस्त्रादिभ्यः कुसीदसूत्राच्च आवसथात् किसरादेः शितः षडेते ठगधिकारे इति कारिका, श्लोकवार्तिकम्। कोऽर्थः तदेव तत्र व्याख्यातः कथयति श्लोकवार्तिकमिदम् इति। कथयति प्राग् वहते ष्ठक् इत्यादौ, ठगिति वा ष्ठगिति वा, ठगिति वा ष्ठगिति छेदः, एवं खलु। इत्यादौ ष्ठगिति वा ष्ठगिति छेदः इति संशयनिवृत्त्यर्थम् आकर्षात् ष्ठल् इति सूत्रे भाष्ये पठितं। नाम संशयस्य निवृत्त्यर्थं तत्र इदं श्लोकवार्तिकं तत्र पठितं वर्तते। नाम क्व ठक् क्व ष्ठक्, नाम ठ इत्यस्य क्व षित्करणं कृतं वर्तते, क्व क्व कृतं वर्तते इति। तदेव तत्र उक्तं। नाम तत्र आकर्षादित्यनेन, नाम वार्तिके मूले पश्यन्तु, आकर्षात्, तेन आकर्षात् ष्ठल् इति सूत्रं विवक्षितम्। अत्रैव चतुर्थाध्यायस्य चतुर्थपादस्य नवमं तत्सूत्रं भवति। सम्यक्। इति सूत्रं विवक्षितम्। अग्रे किमुक्तं मूले पर्पादेः, तत्र कथयति व्याख्याता पर्पादिभ्यः इत्यनेन पर्पादिभ्यष्ठन् इति सूत्रं विवक्षितं। तत्रैव नाम आकर्षात् ष्ठल् इति सूत्रसमनन्तरमेव सूत्रं भवति, दशमं सूत्रम् अस्यैव पादस्य, अस्यैव च अध्यायस्य पर्पादिभ्यष्ठन् इति विवक्षितम्। अग्रे किमुक्तं मूले पश्यन्तु, भस्त्रादिभ्यः इति तत्र कथयति व्याख्याता। भस्त्रादिभ्यः इत्यनेन
भस्त्रादिभ्यः ष्ठन् इति सूत्रं विवक्षितं। तर्हि पश्यन्तु, आकर्षात् ष्ठल् तत्र षित्करणं वर्तते, ष्ठल्। पर्पादिभ्यः ष्ठन् तत्र षित्करणं वर्तते, ष्ठन् इति। भस्त्रादिभ्यः ष्ठन् इत्यत्रापि षित्करणं वर्तते, ष्ठन् इति सूत्रं विवक्षितम्। अग्रे किमस्ति सूत्रे, नाम श्लोकवार्तिके पश्यन्तु। कुसीदसूत्राच्च तत्र पश्यन्तु, कुसीदसूत्रादित्यनेन कथयति खलु, नाम तत्र किं सूत्रं कथयति अग्रे, कुसीददशैकादशात्ष्ठन्ष्ठचौ, एवं खलु। चतुर्थाध्यायस्य चतुर्थपादस्य 31 सूत्रं भवति। अपि च पूर्वं भस्त्रादिभ्यष्ठन् इति पठितं खलु, तत् चतुर्थाध्यायस्य चतुर्थपादस्य 16 सूत्रम्, अर्थात् अस्य एव पादस्य 16 सूत्रं भवति। एवमेव कुसीददशैकादशात्ष्ठन्ष्ठचौ इति 31 सूत्रं भवति अस्यैव पादस्य। कथयति इति सूत्रं विवक्षितं। तर्हि श्लोकवार्तिकस्य प्रथमायां पङ्क्तौ आकर्षात् पर्पादेः भस्त्रादिभ्यः कुसीद इति एतेभ्यः क्रमशः, इति एतैः पदैः क्रमशः एतानि सूत्राणि विवक्षितानि इत्यर्थः, एवं खलु। ततः कथयति आवसथादित्यनेन, अधः गच्छन्तु तृतीयपादे श्लोकस्य, आवसथात् ष्ठल्, अधुनैव यत् सूत्रम् अस्माभिः पठितं, कथयति आवसथात् ष्ठल्, चतुस्सप्ततितमं सूत्रम् अस्य पादस्य यद् वर्तते इति सूत्रं विवक्षितं। सम्यक्। अग्रे किसरादेः इत्यपि अस्ति, तद्विषये कथयति। वार्तिके अस्ति खलु अग्रे किसरादेः, तद्विषये कथयति किं, किसरादेः इत्यनेन किसरादिभ्यष्ठन् इति सूत्रं विवक्षितं। तेन किसरादिभ्यष्ठन् इत्यस्य सूत्रस्य इति सूत्रं विवक्षितं भवति, एवं खलु। किसरादेः शितः षडेते ठगधिकारे, कथयति प्राग्वहते ष्ठक्, अस्य पादस्य प्रथमं सूत्रं यदस्माभिः पठितम्, इत्यधिकारे अर्थात् ठगधिकारे अथवा प्राग्वहतीयाधिकारे, प्राग्वहतीयप्रकरणे वा एतैः सूत्रैः षट् प्रत्ययाः शितः इत्यर्थः, षट् प्रत्ययाः शितः इत्यर्थः। नाम एतैः सूत्रैः एते षट् प्रत्ययाः शितः प्रत्ययः, ष इति येषां ते शितः, एते षट् शितः प्रत्ययाः विवक्षिताः वर्तन्ते इत्यर्थः। नाम विवक्षिताः न विधीयन्ते इत्यर्थः। तर्हि तत्र कथयति, ननु कुसीद इति सूत्रे प्रत्ययद्वये विधानात्, पठितं खलु सूत्रं, कुसीददशैकादशात्ष्ठन्ष्ठचौ, एवं खलु। तत्र कथयति इति सूत्रे प्रत्ययद्वयविधानात्, नाम द्वयोः प्रत्यययोः विधानं तेन सूत्रेण कृतं वर्तते खलु। अतः कथयति एतत् सूत्रषट्कविहिताः, नाम एतैः षड्भिः सूत्रैः विहिताः सप्तप्रत्ययाः लभ्यन्ते इति षट्शितः इति कथमित्यतः आह। तर्हि षट्शितः इति कुतः उच्यते तत्र मूले इत्यतः आह, षडिति मूले पश्यन्तु किमुक्तं, षडिति सूत्रषट्केन विहिताः इत्यर्थः। षड् इत्यस्य को अर्थः क्रियते, नाम सूत्रषट्केन एते प्रत्ययाः विधीयन्ते, प्रत्ययास्तु सप्त। तदेव कथयति अग्रे व्याख्याता, षडित्यनेन सूत्राभिप्रायं षट्त्वं विवक्षितमिति भावः, एवं खलु। प्रत्ययास्तु आहत्य सप्त भवन्ति। सम्यक्। तत्रापि ष्ठनि साम्यं भवति, भस्त्रादिभ्यष्ठन् पर्पादिभ्यष्ठन्, परन्तु देशभेदकारणात् तत्र अर्थभेदोऽपि भवति। सम्यक्। अतः पार्थक्येन समानः सः प्रत्ययश्चेदपि पार्थक्येन एव तस्य परिगणनं तत्र कर्तव्यम्। कथयति नाम सूत्राणि षट् परन्तु प्रत्ययाः सप्त अत्र वर्तन्ते। तर्हि किमर्थमिदं श्लोकवार्तिकमुच्यते, नाम भवन्तः भ्रमं न प्राप्नुयुः, एतेषु यः ठ पठितः वर्तते, ठ इति प्रत्ययः, सः षित् वर्तते इत्यर्थः। समीचीनम्। इति स्पष्टतायै तत्र अस्मिन्नेव सूत्रे भाष्ये, कस्मिन्, आवसथात् ष्ठल् इति, एवं खलु। अत्रैव भाष्यकारेण वार्तिकत्वेन इदं तत्र उक्तं वर्तते। नैव आकर्षात् ष्ठल् इति सूत्रे भाष्ये पठितम्,
आवसथात् ठल् इति न, आकर्षात् ठल् इति इत्यत्र। सम्यक्। एतावान् विशेषः अस्मिन् श्लोकवार्तिके भवति। व्याख्याता अग्रे कथयति, इति तद्धितेषु प्राग् वहति यप्रकरणम्। मूले च कथयति, इति तद्धितेषु ठगधिकारप्रकरणम्। सम्यक्। एवं रीत्या अयम् अथवा प्राग्वहतीयप्रकरणमिदम् अथवा ठगधिकारप्रकरणमिदम् अत्रैव सम्पन्नं भवति। श्वः प्रभृति अग्रिमं प्राग्हितीयप्रकरणमादाय अथवा यदधिकारप्रकरणमादाय वयम् उपस्थिताः भविष्यामः, अग्रे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च प्राग्वहतीयप्रकरणस्यास्य अथवा ठगधिकारप्रकरणस्यास्य 11 अन्तिमश्च पाठः अस्माकं क्रमे अत्र सम्पन्नः भवति। ओम शम्।